शुक्लां विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं चक्षुः तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परः परब्रह्म गुरुः श्रीगुरवे नमः। तस्मै आगर्थाविव सम्पृक्तौ आगर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तथेति प्रतिजग्राह प्रीतिमान् सपरिग्रहः। तथेति प- तथेति प्रतिजग्राह प्रीतिमान् सपरिग्रहः। तथेति प्रतिजग्राह प्रीतिमान् सपरिग्रहः। आदेशं देशकालज्ञः शिष्यः शासितुराश आनतः। आदेशं देशकालज्ञः शिष्यः शासितुरानतः। आदेशं देशकालज्ञः शिष्यः शासितुरानतः। तथा इति प्रतिजग्राह प्रीतिम प्रतिजग्राह प्रतिजग्राह प्रीतिमान् प्रीतिमान् अ, अ, सपरिग्रह सपरिग्रहः सपरिग्रहः आदेशं देशकालज्ञः शिष्यः शासितुः आनतः। अ, शासितुः प्रतिजग्राह प्रतिजग्राह नाम स्वीकृतवान्। अ, कः किं कं प्रतिजग्राह। कः कं प्रतिग्राह आम्, शिष्यः आदेशं शिष्यः प्रति आदेशं प्रतिजग्राह। कस्य कस्य आदेशं। कस्य आदेशं देशकालज्ञः आदेशः। एय్ ओय్ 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 कस्य। हो, आ, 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 शासितुः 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 आदेशं प्रतिजग्राह। इदानीं शिष्यः इत्युक्तं शिष्यः कथं भूतः। शिष्यः देश हम्म, देशकालज्ञः हम्म, आनतः हम्म, आनतः शिष्यः सपरिग्रहः इतोपि। प्रीतिमान् हम्म, हम्म। तर्हि देशकालज्ञः प्रीतिमान् सपरिग्रहः शिष्यः शासितुः आसनं प्रतिजग्राह। आनतः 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 शिष्यः आनतः सन् आनतः सन् आन- शासितुः आदेशं प्रतिजग्राह। तर्हि एवम् उक्तवान् खलु। इदानीं किमिति सुदक्षिणायाः अपि उक्तवान् एवं दिलीपमपि उक्तवान् खलु वसिष्ठः। एवं रूपेण धेनोः तत्र अनुगमनं कर्तव्यम् इति। तर्हि तथा ओम् इति देशकालज्ञः सः इदानीं दिलीपः उच्यते देशकालज्ञः। अत्र देशः कालः इत्यनेन किमपि प्रयतम् इत्युक्तौ देशः नाम विशिष्टदेशः। देशः हम्म, नाम अत्र अग्निसान्निध्यम् अग्निहोत्रादिदेशः इति अभिप्रायः। नाम अग्निहोत्रादिकं यत्र भवति सः देशः। कालः नाम अग्निहोत्र अवसानकालः। नाम यदा अग्निहोत्रः कर्तव्यः कदा अग्निहोत्रः कर्तव्यः कदा अग्निहोत्रं समाप्यते हम्म, इति कुत्र अग्निहोत्रमस्ति कदा क्रियते कदा तत् समाप्यते हम्म, इति विशिष्टदेशं कालं च यः जानाति सः देशकालज्ञः। नाम इदं कथं स्वीकर्तव्यम् इत्युक्तौ किमर्थम् एवं रीत्या उच्यते। अग्निहोत्रम् इदानीं समाप्तम् इति ज्ञायते चेत् तावत्पर्यन्तं
तत्र वि डोंट गो गेट इन बिटवीन एंड डिस्टर्ब हम्म, अवगतं वा हम्म, so if a person don't know what is agnihotra how is agnihotra being done कथं क्रियते इति न ज्ञायते चेत् सः नैव जानाति कदा आरब्धं कस्मिन् अवसाने अवस्थातौ अस्ति इदानीं कदा समाप्यते इत्यादिकं नैव जानाति हम्म, he may intrude and he may interrupt हम्म, कुत्र अस्ति अग्निहोत्रस्य स्थानं यत्र क्वापि होमकुण्डं दृश्यते तत्सर्वम् अग्निहोत्रं वा न तथा नास्ति तर्हि अग्निहोत्रस्य किञ्चित् लक्षणमस्ति तत् कुत्र क्रियते तत्र किं किं भवति इत्यपि सर्वैः न ज्ञातुं शक्यते यः तत् हम्म, शास्त्रं जानाति स एव जानीयात् हम्म, अतः किं भवति अयं जानाति सर्वं कीदृशं भवति अग्निहोत्रं कुत्र भवति कदा क्रियते कदा समाप्यते इति इदम् इदं यत् ज्ञानम् आर्षं ज्ञानं देशकालज्ञानं नाम आर्षं ज्ञानं हम्म, देशकालज्ञानम् आर्षं नाम ऋषिसम्बद्धं कृषि ऋषिसम्बद्धं आ, ऋषिसम्बद्धदेशः ऋषिसम्बद्धः कालः तदुभयं यः जानाति सः देशकालज्ञः इति अभिप्रेतः अत एव प्रीतिमान् प्रीतिमान् नाम किं यस्मिन् प्रीतिः अस्ति सः प्रीतिमान् हम्म, सो फेवरेट् हम्म, प्रीतिमान् सः शिष्यः शिष्यः नाम इदानीं दिलीपः राजा सपरिग्रहः परिग्रहशब्दस्य पत्नी इत्यर्थः हम्म? तर्हि सपत्नीकः पत्न्या सह आनतः सन् आनतः नाम किं विनम्रः विनम्रः न ओबीडियण्ट् आ, रेस्पेक्ट्फुल् आनत वस्तुगत्या आनत शब्दस्य किमर्थं बोयिङ्ग् डौन् युवर् हेड् हम्म, नताननः इति उच्यते नत आननः नतः हम्म, नाम यु बौ डौन् युवर् हेड् आननं नाम हेड् आ, हेड् सो आनतः नाम हू इस् विनयनं विनयेन नम्रः हू इस् हम्बल् बिकास् आफ् रेस्पेक्ट् आनतः सन् विनयनम्रः सन् शासितुः शासितुः नाम गुरुः गुरोः शासनकर्ता शासनं यः नाम आदेशं यः ददाति सः शासिता तर्हि तस्य शासितुः गुरोः वसिष्ठस्य आदेशम् आज्ञां प्रतिजग्राह स्वीकृतवान् ओम किमिति कथं स्वीकृतवान् तथेति प्रतिजग्राह ओम इति स्वीकृतवान् सो हि accepted it in affirmative तथा अव्ययपदम् इति अव्ययपदं प्रतिजग्राह प्रति इति उपसर्गपूर्वक ग्रह धातोः ग्रहधातोः लो लो लिटि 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 मध्यम प्रति प्रथमपुरुषे जग्राह जग्रहतु जग्रुः प्रथमपुरुषे जगत् एकवचनान्त प्रथमपुरुषे एकवचनान्तं प्री प्रीतिमान् अकारान्त पुंलिङ्ग अहः तकारान्त धीमान् लाइक धीमान् तकारान्त पुंलिङ्ग प्रीतिमत् शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं सपरिग्रहः अकारान्त पुंलिङ्ग सपरिग्रह शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपम् आदेशम् अकारान्त पुंलिङ्ग आदेश शब्दस्य द्वितीयाविभक्ति एकवचनान्तं रूपं देशकालज्ञः अकारान्त पुंलिङ्ग देशकालज्ञ शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं शिष्यः अकारान्त पुंलिङ्ग शिष्य शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं शासितुः ऋकारान्त पुंलिङ्ग शासितृ शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपम् आनतः अकारान्त पुंलिङ्ग आनत शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् सपरिग्रहः प्रति परिग्रहेण सह वर्तत इति सपरिग्रहः सः पूर्वपद कर्मधारयः कर्मधारः बहुव्रीहि यदि जी सः पूर्वपद बहुव्रीहि सः पूर्वपद बहु हम्म? बहुव्रीहि वा इल्लन कर्मधारय एव खलु कर्म सः हा सः पूर्वपद कर्मधारः இல்ல கர்மதாரயத்தில் இருக்க बहुव्रीहिல இருக்க द्विपद बहुपद परं पश्यामः बहुव्रीहि एव स्यात् खलु सपुत्रः कः पिता
सपुत्रः पिता। अतः अत्र मुख्यत्वात् बहुव्रीहिः। सः पूर्वपद बहुव्रीहि। देशश्च कालश्च देशकालौ देशकालयोः ज्ञः अथवा देशकालौ जानातीति देशकालज्ञः। इदेन्न समासः देशश्च कालश्च इति द्वन्द्व द्वन्द्वगर्भित षष्ठी तत्पुरुषः अथवा द्वन्द्वगर्भित उपपदसमासः इति वक्तुं शक्यते। उपपदसमासः इति द्वितीया एव तत्र तस्य उपपद इति किमपि संज्ञा भवति। हम्म। आनतः इति अकारान्तशब्दः तावत् तत्र समासः न वर्तते। हम्म। रिसैट् दिस्। तथेति तथेति प्रतिजग्राह प्रीतिमान् सपरिग्रहः आदेशं देशकालज्ञः शिष्यः शासितुरानतः। अथ प्रदोषे दोषज्ञः संवेशाय विशां पतिम्। अथ प्रदोषे दोषज्ञः संवेशाय विशां पतिम्। अथ प्रदोषे दोषज्ञः संवेशाय विशां पतिम्। सूनुः सूनृतवाक् स्रष्टुः विससर्जोदितश्रियम्। सूनुः सूनृतवाक् स्रष्टुः विसस विससर्जो विससर्जोदित जोदितश्रियम्। सूनु विससर्जोदितश्रियम्। विससर्जोदितश्रियम्। अथ प्रदोषे दोषज्ञः संवेशाय अ, विशाम्पतिं सूनुः अ, सूनृत सूनृत सूनृतवाक् सूनृतवाक् स्रष्टुः विस विससर् विस विससर्ज। विससर्ज उदितश्रियम्। हम्म। विससर्ज आज्ञापयामास अथवा त्यक्तवान् इत्यस्मिन् अर्थे। अ, अ, कः कं हम्म। विससर्ज हम्म। अ, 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 स्रष्टुः अ, स- सूनृतवाक्। स्रष्टुःன்றது எப்படி சஷ்டுஹு பிரதமா விபக்தியில இருக்கா? ஸ்ரஷ்டா. उदितश्रियम्। ம். இல்ல ओ இல்ல இல்ல. स्रष्टा प्रथमान्तम् என்ன? सूनृतवाक् सम्यक् दोषज्ञः अथवा सूनुः सूनुः कस्य सूनुः? स्रष्टुः हम्म। स्रष्टुः दोषज्ञः अ, स्रष्टुः सूनुः सूनृतवाक् कं विससर्ज? उदितश्रियम्। विशाम्पतिम् अदे उदितश्रयं विशाम्पतिम्। उदितश्रियं विशाम्पति हाँ। सं कस्मै? अ, संवेशाय। कस्मै संवेशाय कदा? प्रदोषे। तर्हि अथ प्रदोषे दोषज्ञः सूनृतवाक् स्रष्टुः सूनुः उदितश्रियं विशाम्पतिं संवेशाय विससर्ज। अथ प्रदोषे। प्रदोषे दोषज्ञः सूनृतवाक् स्रष्टुः सूनुः विशाम्पतिं ओके நீ சொல்றியா ஒரு வாட்டி? ம். अथ प्रदोषे दोषज्ञः सूनृतवाक् सूनृतवाक् स्रष्टुः सूनुः अ, सूनृतवाक् उदितश्रियं स्रष्टुः सूनुः विशाम्पतिं। उदितश्रियं विशाम्पतिं संवेशाय विससर्ज। अथ नाम अनन्तरं नाम तैः आमिति तथेति यदा आज्ञां स्वीकृतवन्तः तदुत्तरं प्रदोषे नाम रात्रौ
दोषज्ञः नाम यः विद्वान्, दोषज्ञः नाम विद्वान्। विद्वान् अनन्तरं सूनृतवाक्, सूनृतं नाम किं? सत्यं वाक्, सत्यवाक्, सत्यवाक्शीलः। स्रष्टुः सूनुः, स्रष्टुः नाम ब्रह्मणः सूनुः पुत्रः, ब्रह्मपुत्रः। हम्म, स्रष्टुः ब्रह्मणः, हम्म, चतुर्मुखब्रह्मणः सूनुः पुत्रः। यः कः? सः मुनिः। उदितश्रियम्, उदितश्रियं नाम यस्य श्रीः उदिता। उदिता नाम किम्? यस्य श्रीः नाम प्रसिद्धश्रियम् इत्यर्थः। नाम समीचीनं, समीचीन, हाँ समीचीनं, समीचीना श्रीः अस्ति तस्य सकाशे। विशाम्पतिं नाम हाँ राजानं, विशाम्पतिः नाम राजा, मनुजेश्वरं हाँ विशाम्पतिं राजानं। संवेशाय नाम निद्रायै, संवेशः नाम निद्रा, हाँ हाँ? हाँ संवेशः इति उच्यते। इति उक्तं खलु, हम्म, स्यान्निद्रा शयनं स्वापः स्वप्नः संवेश इत्यपि। निद्रा शयनं स्वापः स्वप्नः संवेशः, एते सर्वेपि निद्रावाचकाः। संवेशाय विससर्ज, आज्ञापितवान् नाम भवन्तः गच्छन्तु, गत्वा स्वपन्तु। हाँ ओके, புரிஞ்சுதா? இல்ல ஜி அந்த அவர் நைட் டைம்ல வந்து அந்த இப்போ like, so அந்த afterwards, after they agreed, ஆ दोषज्ञः कः इदानीं? सः ஆ मुनिः मुनिः तं राजानं निद्रायै आज्ञापितवान्। गो एंड स्लीप, ஆ as it is night, late night, you go and sleep. So therefore he left, I mean, he gave them permission to go and sleep. ஆ ஆ अथ अव्ययपदं प्रदोषे अकारान्त पुंलिंग प्रदोष शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं दोषज्ञः अकारान्त पुंलिंग दोषज्ञ शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं संवेशाय अकारान्त पुंलिंग संवेश शब्दस्य चतुर्थी विभक्ति एकवचनान्तं रूपं विशाम्पतिम् इकारान्त पुंलिंग विशाम्पति शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं सूनुः उकारान्त पुंलिंग सूनु शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं सूनृतवाक् चकारान्त पुं वस्तुगत्या वाक् शब्दः स्त्रीलिङ्गः, तथापि प्रकृते बहुव्रीहिरिति कृत्वा पुंलिङ्गे। चकारान्त पुंलिंग सूनृतवाक् शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं स्रष्टुः ऋकारान्त पुंलिंग स्रष्टृ शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं विससर्ज वि इत्युपसर्गपूर्वक हा, ससर्ज ससर्जतुः सृज धातुः स्यात्, सृज धातुः। विदधातोः इति मध्यम प्रथमपुरुषे एकवचनात्। लिटि प्रथमपुरुष एकवचनान्तं रूपम् उदितश्रियम् ईकारान्त स्त्रीलिंग उदित पुंलिङ्गः प्रकृतेपि पुंलिङ्गे, यतः अत्रापि बहुव्रीहिर्भवति। अ, अ, ईकारान्त हा, ईकारान्त पुंलिंग उदितश्री शब्दस्य अ, अ, द्वितीया विभक्ति एकवचनान्तं विशाम्पतिः इति अलुक् समासः। यदि चि अलुक्, विशाम्पतिः। विशाम्पतिः आलुक् वस्तुगत्या तत्र विभक्तेः लोपः स्यात् खलु समासेषु, अत्र लोपः न भवति। सूनृतवाक्, सूनृता वाक् यस्य सः सूनृतवाक्, बहुव्रीहिः। उदिता श्रीः यस्य सः उदितश्रीः। दोषं दोषान् जानाति इति दोषज्ञः। Recite the shloka once. अथ प्रदोषे दोषज्ञः संवेशाय विशाम्पतिम् सूनुः सूनृतवाक् स्रष्टुर्विससर्जोदितश्रियम्